आयोधने वा किं कार्यं पृच्छ्यतामेष दुर्मतिः। रावणस्य वच श्रुत्वा बृहस्तो वाक्यमब्रवीत्। समास्वहिसि वसिः पत्रं तेन वि कार्याद्वया कपे। यदि दावत् मिन्त्रेण प्रेक्षितो रावणालयं तत्त्वमाज्ञाहि मा बुद्धे वयं वानरमोक्ष्यसे। यदि वैश्रवणस्य त्वं यमस्य वरुणस्य च चाररूपमिदं कृत्वा प्रविष्टो न पुरीमिमां विष्णुना प्रेक्षितो वाभिदूतो विजयाङ्क्षिणा। न हि ते वानरं तेजो रूपमात्रं तु वानरं तत्त्वदः कथयस्वाद्य ततो वानरमोक्ष्यसे।